भवेनादिभवे भवस्महां भवो ॐ भवाय नमः नमो वामदेवाय नमो देवेश्वराय नमः श्रेष्ठाय नमः रुद्राय नमः त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्माज्वलं देवैरोचनीं कर्मफले जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवेनादिभवे भवस्महां भवत् आत्मगोत्रोद्भवस्य राजेन्द्र रेड्डी नामधेयस्य धर्मपत्नी लक्ष्मी सौभाग्यवती लता देवी नाम्नीं सकुटुम्बस्य सपरिवारस्य गोत्रं गोत्रोद्भवस्य वंशोद्भवस्य महेश रेड्डी नामधेयस्य सकुटुम्बस्य मेघांश रेड्डी नामधेयस्य सकुटुम्बस्य सपरिवारस्य अनंడి आयुः आरोग्यम ऐश्वर्यम मनो वांछा फल सिद्ध्यर्थम इष्ट काम्यार्थ फल सिद्ध्यर्थम धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम व्यापार अभिवृद्ध्यर्थम श्री लक्ष्मी गणेश्वर स्वामी देवता मुद्दिश्य श्री लक्ष्मी गणेश्वर स्वामी देवता प्रीत्यर्थम श्री महाकाली महालक्ष्मी महासरस्वती बाला त्रिपुर सुंदरी राजराजेश्वरी ललिता परमेश्वरी परांबा उद्दिश्य श्री परांबा प्रीत्यर्थम श्री आदित्यादि नवग्रह देवता प्रीतिस्य श्री आदित्यादि नवग्रह देवता प्रीत्यर्थम श्री वरसिद्धि विनायक स्वामी देवता मुद्दिश्य श्री वरसिद्धि विनायक स्वामी देवता प्रीत्यर्थम श्री पार्वती राजराजेश्वर स्वामी देवता मुद्दिश्य श्री पार्वती राजराजेश्वर स्वामी देवता प्रीत्यर्थम ब्राह्मण सहायेन प्रातः काल पूजाम् अहं करिष्ये श्री लक्ष्मीगणेश्वर स्वामी देवता मुद्दिश्य श्री लक्ष्मीगणेश्वर स्वामी देवता प्रीत्यर्थम श्री परांबा मुद्दिश्य श्री परांबा प्रीत्यर्थम श्री आदित्यादि नवग्रह देवता मुद्दिश्य श्री आदित्यादि नवग्रह देवता प्रीत्यर्थम श्री वरसिद्धि विनायक स्वामी देवता मुद्दिश्य श्री वरसिद्धि विनायक स्वामी देवता प्रीत्यर्थम ब्राह्मण सहायेन प्रातः काल पूजनं करिष्ये रंगत्वेन कलशाराधनं च करिष्ये कलश पूजार्थं कलशस्य मुखे विश्वकण्ठे रुद्रसमाश्रिता मूले तत्र स्थितो ब्रह्मा देवमातृणाश्रिता वृक्षौ दुरागाः सर्वे सप्तद्वीपा वसन्तः नोरेव ज्योतिरुपसमारायुप्रमोषे कलशस्य वर्णदेवताभ्यो नमो नमः देवमात्मानं पूजा द्रव्यान् सम्प्रोक्ष्य ओं भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरनीरङ्गैस्तोषभागं विषयदेवायं जलायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिषो विश्वदेवीः स्वस्ति नो बृहस्पतिर्दधातु ओम
नमः श्री गौरीसहित लक्ष्मीश्वर स्वामी देवताभ्यो नमो नमः प्रातस्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितकण्डलयुग्मम् उद्दण्डविघ्नपरिखण्डन चण्डदण्डम् आखण्डलादिसुरायक वृन्दवन्द्यम् मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं नतेतरादिभीकरं नवोदितार्कभास्वरं नमः सुरारिनिर्जरं नतादिकामरुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं नमाश्रये परात्परं निरन्तरम् शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे विघ्नध्वान्तनिवारणैकतरुणिर्विघ्नाटवीह भव्यपाट् विघ्नव्यालकुलस्य मत्तगरुडो विघ्नेव पञ्चाननः विघ्नोत्तुङ्गगिरिप्रवेदनपविर्विघ्नाद्विजुम्बोद्भवो विघ्नाघौगणप्रचण्डपवनो विघ्नेश्वरः पातु माम् वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्रयंबिके गौरी नारायणी नमोस्तुते लक्ष्मीगणेश्वर भगवान की जय हर नमः पार्वती पतये हर हर महादेव हर गौरी लक्ष्मीश्वराय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि हितासं समर्पयामि पादयो पाद्यं समर्पयामि ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् दक्षिणेश्वराय नमः अर्घ्यं समर्पयामि ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् हस्तयोर्घ्यं समर्पयामि ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् आचमनीयं समर्पयामि औपचारिकस्नानं नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदरीगदन्ताय विघ्नविनाशिने शिवदूताय श्रीवरदमूर्तये नमः गौरी लक्ष्मीगणेश्वराय नमः औपचारिकस्नानं समर्पयामि पंचामृतस्नानं ओम आप्यायस्व समेतु देवश्वतः सोमवृष्ट्या अवावाचस्य संघते क्षीरेण स्नपयामि ओम दधिक्रावर्णोऽकार्षं जिष्णारस्य वाजनः सुरभिनोपकारणत्रायुं सितारतो स्नपयामि ओम शुक्रमसे ज्योतिरसे तेजोसे देवो वस्वविदोत्पुनः वच्चित्रेण पवित्रेण वसो सूर्यश्च रश्मिभिः आब्जेन स्नपयामि
समर्पयामि ओम मधुवातारुताय ते मधुक्षरन्ति सिन्धवः माभिर्नः सन्तोषते मधुनक्तामुतोषते मधुवत्पात्रिगं रजः मधुज्जौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागं वास्तु सूर्यः माभिर्गावो भवन्तु नः आश्रपयामि स्वादुपवस्य दिव्याय जन्मने स्वादरिन्द्राय सोवीतुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पते मधुमागं मदाब्जः शर्करया स्नपयामि गौरीतलक्ष्मणेश्वराय नमः पञ्चामृतस्नानं समर्पयामि फलोदकस्नानं या फलिनीर्या अफल अपुष्पाय पुष्पिणी बृहस्पते प्रशस्तानो मुञ्चन्तकुं हसः गौरीतलक्ष्मीश्वराय नमः औपचारिक स्नानं समर्पयामि औपचारिक स्नानं समर्पयामि पंचामृतल वयदेव औपचारिक स्नानं समर्पयामि पंचामृत स्नानानन्तरं फलोदक स्नानानन्तरं शुद्धोदक स्नानं समर्पयामि हरिः ओम सज्जोजातं प्रपद्यामि सज्जोजाताय वै नमो नमः भवे भवेनादि भवे ववस्ममां भवोद्भवाय नमः नमो वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूषितमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदाशिवो शान्ति शान्ति शान्तिः गौरीशेतलक्ष्मीश्वर स्वामी देवताभ्यो नमो नमः ॐ गौरी विमाय सलिलानि दक्षजेकपदे द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूषी सहस्राक्षरा परमेभ्यो मन् ॐ दामज्ञवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः गौरीलक्ष्मणेश्वराय नमः शुद्धोदकस्नानं समर्पयामि वस्त्रम् अभिवस्त्रा शुभसंज्ञर्षाभिधेन सुदुगा पूयमानः अभिचन्द्रावर्तमेनो हिरण्यभ्यस्वा रजनो देव नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ गणाधिपाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ बालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः रथमूर्तये नमः ॐ लक्ष्मीगणेश्वराय नमः नानाविधपरमलपत्रपुष्पाञ्जलिं समर्पयामि धूपं लाक्षासम्मिलितैः सिताम्बरसहितैः श्रीवाससम्मिश्रितैः कर्पूरागलितैः सिता
తే పరికల్పయామి జననీ ధూపత్వమంగీ కురు దివ్యైర్నానాగంధైః సంవిధాం ఆగ్రేయ సర్వదేవానాం ధూపోజం ప్రతిగృహ్యతాం గౌరీంద్రక్షణేశ్వరాయ నమః ధూపమాగ్రాపయామి రత్నాలంకృత హేమపాత్రనిహితైర్గోసర్పిషాదీపితైః దీపైర్దీర్ఘతరాంధకారవిదురైర్వార్గకోటిప్రభైః ఆతామ్రజ్వలదుజ్వలజ్వలనవద్రత్నప్రదీపైः సదా మాతస్వామహామాతరాదందిరం నీరాజయామ్యంబికే గౌరీదక్షిణేశ్వరాయ నమః దీపం దర్శయామి ఉపదీపాంతరం శుద్ధమాచమ్యం సమర్పయామి నైవేద్యం నివేదయామి తామ్రమ్రరంభావల సంయుతానీం ద్రాక్షాఫలక్షౌద్ర సమన్వితాని సనారికేలాళిషాళిమాని ఫలాని దేవి సమర్పయామి కూష్మాండకోశాదక సంయుతాని జంబీరనారంగ సమన్వితాని సవీరపురాణి సజాంబవాని ఫలాని దేవి సమర్పయామి ఓర్భవస్వహం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ ఓం ప్రాణాయ స్వాహా ఓం అపానాయ స్వాహా ఓం యనాయ స్వాహా ఓం దానాయ స్వాహా ఓం సమానాయ స్వాహా ఓం బ్రహ్మణే నమః గౌరీంద్రక్షిణేశ్వరాయ నమః సంభావితమారీకేల చక్రమహానైవేద్యం నివేదయామి అనేక విధఫలాని సమర్పయామి మధ్యే మధ్యే పానీయం సమర్పయామి హస్త ప్రక్షాళనం సమర్పయామి ప్రక్షాళనం సమర్పయామి పాద ప్రక్షాళనం సమర్పయామి చంద్రయ్య క్రోధత్వం సమర్పయామి భూయీవరదాంబరం పూర్వడు భూయీవరదాంబరం సమర్పయామి అనుకునే భూయీవర సకర్పూరయరణాయ వల్లీధరయుతం ముక్తాచూర్ణ సమాయుక్తాం తాంబూలం ప్రతిహృక్ష్యతాం గౌరీంద్రక్షిణేశ్వరాయ నమః తాంబూలం సమర్పయామి హిరణ్యగర్భగర్భస్థం ఏవ వీలం విభావసో అనందం న్యవరదం మదశాంతిం ప్రయశ్చ మే స్వర్ణపుష్పదక్షిణాన్ సమర్పయామి మహానిరాజనదీపం దర్శయామి మంగళమహానీరాజనదీపం ఓం సమ్రాజం చ విరాజం చాభి శ్రీర్యాచనాగృహే లక్ష్మీరాష్ట్ర ఓం సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే గౌరీ నారాయణి నమోస్తుతే ఓం సమ్రాజం చ విరాజం చాభి శ్రీర్యాచనాగృహే శ్రీరాష్ట్రస్యాముఖేదయామాసం శ్యామసేమానోశంసేత్యాదవేదోగామిష్టం హృదయం జగదో అభిప్రదత్నాగై శ్రియామా పరిపాదయా గౌరీంద్రక్షిణేశ్వరాయ నమః మహానీరాజనదీపం దర్శయామి మంత్రపుష్పం నేను తీసేసిన నమస్కారం చేయమని విధానం వాగ్వరం పట్టుకోకపోతే అది మార్చాలి నమస్కారం చేయండి అందరూ నమస్కారం చేయండమ్మా లక్ష్మణేశ్వర స్వామి పరిపూర్ణాగ్రహ ప్రసాద సిద్ధిరస్తు దివ్య మంత్ర పుష్పాంజలిం సమర్పయామి ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నోదంతి ప్రచోదయాదో ఓం కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి దుర్గే ప్రచోదయాదో ఈశానః సర్వవిద్యానాం ఈశ్వరః సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మణోధిపతి బ్రహ్మ శివో మే అస్తు సదాశివో శాంతి శాంతి శాంతి
సమర్పయామి నమస్కారం సమర్పయామి నమస్కారం కరోమి నమస్తే నమస్తే ప్రభో శంభుసూనో నమస్తే నమస్తే ప్రభో జ్ఞానభారో నమస్తే నమస్తే ప్రభో పాపహారిన్ నమస్తే నమస్తే ప్రభో మోక్షకారిన్ విఘ్నేశ్వరాయ వరదాయ సురప్రియాయ లంబోదరాయ సకలాయ జగద్వితాయ నాగారణాయ శృతియజ్ఞ విభూషితాయ గౌరీసుతాయ గణనాథ నమో నమస్తే లక్ష్మణే గౌరీ లక్ష్మణేశ్వరాయ నమః నమస్కారాన్ సమర్పయామి రక్తోత్పలారక్తకళా ప్రభాభ్యాం ధ్వజోర్ధ్వరేఖా పులిశాం కుశాభ్యాం అశేష బృందారక వందితాభ్యాం నమో భవానీ పద పంకజాభ్యాం గౌరీ లక్ష్మణేశ్వరాయ నమః నమస్కారాన్ సమర్పయామి పూజాం కరిష్యే ఆచ్ఛాదయామి శామరం వీదయామి లక్ష్మణం దర్శయామి నృత్యం దర్శయామి కావ్యం శ్రావయామి కావ్యం శ్రావయామి అంబ శశిబింబ శ్రీ కరుణాంతరంగా అభయదాయి శ్రీహరి ఆత్మవిద్యా సకల నిగమ వేద్య సమయాచార సేవ్య శరణు శరణం శృంగేరి శారదాంబ గౌరీ లక్ష్మణేశ్వరాయ నమః కావ్యం శ్రావయామి ఆదోజమావాయామి పుష్పమారోహయామి పరమారోహయామి ఆరోహయామి సమస్తరాజోపచార దేవోపచార శిక్షోపచార పంచోపచార అనండి మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిప యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తు మే హరేణ ఛానారాధిషోపచార ప్రాతకాల మధ్యాహ్నకాల పూజనేన భగవాన్ సర్వాత్మకః సర్వం శ్రీ లక్ష్మీ గణేశ గౌరీ సహిత లక్ష్మీ గణేశ్వర స్వామి శ్రీ లక్ష్మీ గణేశ్వర స్వామి పరిపూర్ణానుగ్రహ ప్రసాద సిద్ధిరస్తు తథాస్తు ఓం స్వస్తి అధానవగ్రహ పూజాం ఆరోగ్యం సవిదాతనోతు భవతాం ఇందుర్యశో నిర్మలం భూతిర్భూపి సుధాసుధాం సుతరయ ప్రజ్ఞాం గురుర్గౌరవం కావ్యః కోమలవాగ్విలాసమతులం మందోముదం సర్వదా రాహుర్బాహుబలవిరోధిషటనం ఏకః కులస్యోన్నతినో ఓం జపాకృష్ణసంగాసంగాసిరేయం మహాద్యుతిం సమోఘ్రం సర్వపాపజ్ఞం ప్రణతోస్మి దివాకరం ఓం ఊర్ధ్వస్వః సూర్యగ్రహమవాయామి స్థాపయామి పూజయామి సాంగం సాయుధం సవాహం శక్తిం పత్రాసమేతం అధిదేవతా ప్రత్యదేవతా సహిత సూర్యగ్రహమవాయామి స్థాపయామి పూజయామి ఓం అధిశంకలుషారాభం క్షీరార్ణవసభవం నమామి శిశిరం సోమం శంభోర్మకుటభూషణం ఓం ఊర్ధ్వస్వః సాంగం సాయుధం సవాహం శక్తిం పత్రాసమేతం అధిదేవతా ప్రత్యదేవతా సహిత చంద్రగ్రహమవాయామి స్థాపయామి పూజయామి ధరణీ గర్భసంభూతం విద్యుత్కాంతి సమప్రభం కుమారశిక్షైహస్తం తం మంగళం ప్రణమామ్యహం ఓం భూర్భువస్వః సాంగం సాయుధం సవాహం పత్రాసమేతం అధిదేవతా ప్రత్యదేవతా సహిత అంగారకగ్రహమవాయామి స్థాపయామి పూజయామి ప్రియంగ
कलिका श्यामं रूपेण प्रतिबंभुतं सौम्यं सद्गुणोपेतं तं बुधं प्रणमाम्यहम्। ओम भूर्भुवस्वः साङ्गं स्वायुधं सवाहं शक्तिं पतित्वा समेतं अधिदेवता प्रत्यदेवता सहिता उदग्रहमवाज्यामि स्थापयामि पूजयामि। देवानां च ऋषीणां च तुङ्गां सन्निभं त्रिलोकेशां प्रतिपदां तं बृहस्पतिं प्रणमाम्यहम्। ओम साङ्गं सायुधं सवाहं शक्तिं पतित्वा समेतं अधिदेवता प्रत्यदेवता सहिता बृहस्पतिग्रहमवाज्यामि स्थापयामि पूजयामि। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ओम भूर्भुवस्वः साङ्गं स्वायुधं सवाहं शक्तिं पतित्वा समेतं अधिदेवता प्रत्यदेवता सहिता शुक्रग्रहमवाज्यामि स्थापयामि पूजयामि। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं शनैश्वरं प्रणमाम्यहम्। ओम भूर्भुवस्वः साङ्गं सायुधं सवाहं शक्तिं पतित्वा समेतं अधिदेवता प्रत्यदेवता सहिता शनैश्वरग्रहमवाज्यामि स्थापयामि पूजयामि। अर्धगायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ओम भूर्भुवस्वः साङ्गं सायुधं सवाहं शक्तिं पतित्वा समेतं अधिदेवता प्रत्यदेवता सहिता राहुग्रहमवाह्यामि स्थापयामि पूजयामि। पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ओम भूर्भुवस्वः साङ्गं सायुधं सवाहं शक्तिं पतित्वा समेतं अधिदेवता प्रत्यदेवता सहिता केतुगणमवाह्यामि स्थापयामि पूजयामि। प्रियादित्याय नमः ब्रह्मदेवताभ्यो नमो नमः। आरोग्यं सविता तनोतु भवताम् इन्दुर्यशो निर्मलं भूतिर्भूमिसुता सुधां सुतनय प्रज्ञां गुरुर्गौरवं काव्यः कोमलवाग्विलासमधुरं मन्दोमुदं सर्वदा राहुर्बाहुबलविरोधशमनं केतुः आदित्य सोमाय मंगलाय बुधाय च गुरुशुक्रशनेभ्यश्च राहवे केतवे नमः। आदित्यानाग्रदेवताभ्यो नमो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि दासनोर्मं पादयोः पाद्यं समर्पयामि हस्तयोः आर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि औपचारिकस्नानम् ओम भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। औपचारिकस्नानं समर्पयामि पञ्चामृतस्नानं पंचामृतैर्पञ्चमन्त्रैः श्रावयत् परमेश्वरे यादं महाद्गौरीं पद्माक्षीं पद्मसम्भवे आदित्यानाग्रहदेवताभ्यो नमो नमः। पञ्चामृतस्नानं समर्पयामि शुद्धोदकस्नानं नमः शम्भवे समयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। आदित्यानाग्रहदेवताभ्यो नमो नमः। शुद्धोदकस्नानं समर्पयामि वस्त्रम् अभिवस्त्रासुसंज्ञाविषाविधेन सुदगाभ्युयमाना अभिचन्द्रावर्तमेनो हिरण्यक्षस्वान् प्रणितो देवसोमा। श्री आदित्यानाग्रहदेवताभ्यो नमो नमः। वस्त्रैकं समर्पयामि वस्त्रोपवस्त्रार्थं कार्पासवस्त्रं समर्पयामि यज्ञोपचारार्थं समर्पयामि गन्धं
वस्त्रोपवस्त्रार्थं कार्पादवसं समर्पयामि यज्ञायुधार्थं समर्पयामि गन्धं गन्धद्वारान्द्रादर्शां नित्यपुष्टां करीशनीम् ईश्वरीकं सर्वभूतानां स्वाभ्यो वक्फये श्रियं श्री आदित्यालोकदेवताभ्यो नमः गन्धां धारयामि अक्षतां धवलां शुभ्रां धारयन्तमिश्रिताम् अक्षतान् अर्पयिष्यामि अलङ्काराय ते नमः अलङ्करणार्थमक्षतां समर्पयामि पुष्पैः ओम ऐरोगैः पर्येजिबाहुं जायेजिं परिभाधमाना पुष्पाभिगुणानि विद्वान् परिवारवीश्वरः हरिद्रादित्यालङ्कृताभ्यो नमः हरिद्रार्पयामि ओम यागं गौर्यासनी वारीयानागाया सरस्वती इन्द्राणीमखौदेवान् स्वस्ते सुमङ्गलीत्यं मधोरिमागं समेत भाग्यवस्मै दत्वायादात्तं विपरेतनः कुङ्कुमेवं समर्पयामि प्रवासद्रव्याणि समर्पयामि सुद्रव्याणि समर्पयामि पुष्पैः पूजयामि ॐ सूर्याय नमः ॐ चन्द्राय नमः ॐ अंगारकाय नमः ॐ बुधाय नमः ॐ बृहस्पतये नमः ॐ शुक्राय नमः ॐ शनेश्वराय नमः रामे नमः ॐ केतवे नमः मंत्रपुष्पम ओम ओम भास्कराय विद्महे महाद्युतिकराय धीमहि आदित्य प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शुभो मे अस्तु सदाशिवो शान्ति शान्ति शान्तिः श्री आदित्यानामदेवताभ्यो नमो नमः दिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मनमस्कारान् समर्पयामि नमस्कारान् करोमि आरोग्यं सविदा तनोतु भवताम् इन्द्वर्यशो निर्मलं भूतिर्भूमि सदा सुरामृतनय प्रज्ञां गुरोर्गौरवं काव्यः कोमलवाग्विलासमतुलं मन्दोमुदं सर्वदा राहुर्बाहुबलविरोधशमनं हेतुः कुलस्योन्नतिम् आदित्यानागदेवताभ्यो नमो नमः नमस्कारान् समर्पयामि पुनः पूजां करिष्ये सुश्रमाच्छादयामि सामरं विजयामि तर्पणं दर्शयामि वृक्षं दर्शयामि आवाक्यं श्रावयामि अमोयवायमारोयामि समस्तराजोपचारदीपोपचारशस्योपचार अननिमन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरा यत्पूजितं मया देव परिपूर्णं ततस्तु मे अनेन च्छानावनाशोधोदारकालवच्छानकालपूजनेन भगवान् सर्वात्मकः सर्वं श्री आदित्यादि नवग्रहमण्डलदेवता दिव्यचरणारविन्दार्पणमस्तु यजमानस्तकाम्यातपसिद्धिरस्तु तथास्तु ओम रक्षाबन्धनमुहूर्तः सुमुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त अनुकूल्यता फलसिद्धिरस्तु ॐ बृहत्सावक्षत्रभुद्रुद्धवृष्ट्या दृष्टुभौषक्षुभितमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वादेन सकरेण रक्षाम् रक्षादानमुहूर्तस्मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता फलसिद्धिरस्तु श्रीलक्ष्मीगणेश्वर
स्वामी परिपूर्णानुग्रह प्रसाद सिद्धिरस्तु तथास्तु या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः ॐ क्षत्रवद्वृद्धवृष्णियम् दृष्टुबोधश्रुतिरमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं देवेन सकरेण रक्षा रक्षादानमुहूर्तस्सु मुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त अनुकूल्यता फलसिद्धिरस्तु श्रीलक्ष्मीगणेश्वर स्वामी परिपूर्णानुग्रह प्रसाद सिद्धिरस्तु ग्रह देवता परिपूर्णानुग्रह प्रसाद सिद्धिरस्तु तथास्तु ओम स्वस्ति फलं मनोरथं भद्रप्रवर्धनं यस्मात् तस्मात् ब्रह्मे सदशान्तिं प्रयच्छ मे भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षवीर्यजत्राः श्रीरङ्गैस्तुष्टुवागुंस्तनूभिः विषेम देवायुधं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिषो रिषणीमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ अश्वदायी च गोदायी धनधायी महाधने फलं मे दुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं पाद्यं गङ्गादिसंयुतं विघ्नराजगृहेणेदम् भगवन् भक्तवत्सला श्रीवरसिद्धिविनायक स्वामी देवताभ्यो नमः पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि अर्घ्यं च फलसंयुक्तं गन्धपुष्पाक्षतैर्युतं गणाध्यक्ष नमस्तेस्तु गृहाणा करुणानिधि श्रीवरसिद्धिविनायक स्वामी देवताभ्यो नमः हस्तयोः अर्घ्यं समर्पयामि शुद्धमानमण्यं समर्पयामि विनायक नमस्तुभ्यं त्रिदलेन अभिवन्दिता गंगोदकेन शुद्धेन शीघ्रमागमनं गुरु श्रीवरसिद्धिविनायक स्वामी देवताभ्यो नमः शुद्धमागम्यं समर्पयामि मधुपर्कं दध्याद्यमधुसंयुक्तं मधुपर्कं मया हृतं गृहाण सर्वलोकेशा गणनाथ नमोस्तुते श्रीवरसिद्धिविनायक स्वामी देवताभ्यो नमः मधुपर्कं समर्पयामि स्नानं पंचामृतस्नानं पयोधनिकृतो वेदं शर्करामधुसंयुतं पंचामृतस्नानमिदं गृह्यतां गणनायका ओम आव्याजसुता समेत विश्वस्वामृष्ट्यां प्रवाजस्य संगले क्षीरेण श्रमयामि ओम दधिक्रावर्णो आकाशं जिष्णोरस्य वाजिना सर्वविनोगागरत्नायं जिलालसो दत्ता श्रमयामि ओम शुक्रमसे ज्योतिरसे देवोसे देवो वस्सविदोत्पुरा त्वच्चित्रेण पवित्रेण भोस्तूर्यश्रश्मिः आज्येन श्रमयामि ओम मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वेर्न सन्तोषते
मधुमान्नो वनस्पतिर्मधुमागुम्मस्तु सूर्यः माद्वेर्गावो वन्तुना मधुना आश्रमयामि स्वादुपवस्य दिव्याय जन्मने स्वादिन्द्राय धवीतुराम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुं मधाक्षः शर्करया श्रमयामि श्रीवरसिद्धिविनायक स्वामी देवताभ्यो नमो नमः पञ्चामृतस्नानं समर्पयामि फलोदकस्नानं याः परिनीर्याः फलापुष्पाया संस्थिनी बृहस्पते बृहोत्तारो मञ्जन्वकुं हसः श्रीवरसिद्धिविनायक स्वामी देवताभ्यो नमो नमः फलोदकस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि गङ्गादिसर्वतीर्थेभ्यश्चां गङ्गादितीर्थेभ्यश्च आवृतः अमलैर्जलैः स्नानं कुरुश्च भगवान् उमापुत्र नमोऽस्तु ते श्रीवरसिद्धिविनायक स्वामी देवताभ्यो नमो नमः शुद्धोदकस्नानं हरिः नमस्कारं भद्रं कर्णेभिः देवाः भद्रं पश्येमाक्षवीर्यजत्राः श्रीरङ्गैस्तुष्टुवांस्तनोभिः विषयेमदेवायदं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति हरिः नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवगतारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवजोर्ध्वरात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्ता त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यसि सर्वं जगदिदं त्वयि प्रच्येति त्वं भूमिरापो निरो निवः त्वं चत्वारि वाक्पर्विलापदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः स्वां
चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरूं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुतुलसितं तारेण रुद्धम् एतत्तमनुष्यरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तिरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशी विद्या गणकऋषे ऋग्यद्गायत्रे छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदञ्च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूताङ्गुरुविद्याज्जौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो पुरातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदरी गदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः सर्वं श्रीवरसिद्धिविनायक स्वामी देवता दिव्यचरणार्पणमस्तु। लक्ष्मी गणेश्वर भगवान की जय। हर नमः। ओम गजाननाय नमः। ओम लंबोदराय नमः। ओम शूर्पकर्णाय नमः। ओम विघ्नहर्ताय नमः। गौरी हर को मातलिए गुड़ लड्डू साई सुरवर को महिमा कही न जाए लागत हो पद को जय देव जय देव जय जय श्री गणराज विद्या सुखदाता धन्य तुम्हारो दर्शन मेरा मन रमता जय देव जय देव अष्टौ सिद्धि दासी संकट को भैरी विघ्न विनाशन मंगल मूर्धाधिकारी कोटि सूरज प्रकाश ऐसी छवि तेरी कंठस्थल मदमस्तक चूले शशि विद्या सुखदाता धन्य तुम्हारो दर्शन मेरा मन रमता जय देव जय देव भाव भगत से कोई शरणागत आवे सन्नत संपद सबही भरपूर पावे ऐसे तुम महाराज मोको अति भावे हो सारी नंदन निश्चित गुण गावे जय देव जय देव जय जय श्री गणराज विद्या सुखदाता धन्य तुम्हारो दर्शन मेरा मन रमता जय देव जय देव